तीन देव, उग्र भैरव, नरसिंह, 11 मुखी हनुमान जी का यह शत्रु मारण तांत्रिक मंत्र बजाकर सुनते ही आपका शत्रु गायब हो जाएगा। क्योंकि हमारे जीवन में कुछ शत्रु ऐसे भी होते हैं जो सामान्य प्रयासों से शांत नहीं होते हैं। इनका अस्तित्व ही महाविनाश पर टिका होता है। भक्तों, जब कोई दुष्ट शत्रु अपने पाप कर्म और पापी बल से आपको चारों ओर से घेर लेता है, तब यह तीन शक्तियों के महासंहार मंत्र की शक्ति उसे पल भर में मिटा देती है। क्योंकि इन ईर्ष्यालु शत्रुओं का बल इतना अधिक होता है कि ये आपके सौख्य और कीर्ति को प्रतिपलम क्षीण करने का प्रयास करते हैं। इनके लिए सामान्य उपाय नहीं बल्कि तत्काल विलुप्ति ही एकमात्र समाधान है। भक्तों, आज मैं उन्हीं दुष्ट शत्रुओं के मूल अस्तित्व को शून्य कर देने वाले और दुष्टों के बल को पूरी तरह भंजय भंजय करने वाले उग्र भैरव, नरसिंह और 11 मुखी हनुमान जी के सबसे उग्र प्रभावशाली तांत्रिक मंत्र का उच्चारण पाठ करने जा रहा हूँ। इस महामंत्र के श्रवण से कोई भी भक्त विघ्न नाश पाकर जीवन में अखंडम आयु और विजय प्राप्त कर सकते हैं। अगर आपके दुष्ट शत्रुओं का तेज बहुत बढ़ गया है और उसकी नकारात्मकता आपको पीड़ा दे रही है, तो आप अपनी निराशा और चिंता को त्याग कर भैरव, नरसिंह और 11 मुखी हनुमान जी का ध्यान करके शत्रु बाधा से मुक्ति और नित्य रक्षा की विनती करते हुए इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुने। मंत्र पाठ शुरू होते ही तीनों देव आपके जीवन से शत्रु बाधा को गायब करते हुए आपकी सभी मनोकामनाओं की पूर्ति करना प्रारंभ कर देंगे। क्योंकि ये बहुत ही प्रभावशाली और अत्यंत चमत्कारी मंत्र है। भक्तों, सच्ची श्रद्धा भाव से पूरा श्रवण करें। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्रायो महासंहार रूपायो एकादश मूर्तये उग्र तेजायो सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनम नित्यम रक्ष रक्ष मम कीर्तिम आयुः च अखंडम कुरु कुरु अभयम प्रदाय प्रदाय सर्वत्र विजयम यशः च नित्यम प्रदाय हुम फट स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्रायो महासंहार रूपायो एकादश मूर्तये उग्र तेजायो सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनम नित्यम रक्ष रक्ष मम कीर्तिम आयुः च अखंडम कुरु कुरु अभयम प्रदाय प्रदाय सर्वत्र विजयम यशः च नित्यम प्रदाय हुम फट स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्रायो महासंहार रूपायो एकादश मूर्तये उग्र तेजायो सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनम नित्यम रक्ष रक्ष मम कीर्तिम आयुः च अखंडम कुरु कुरु अभयम प्रदाय प्रदाय सर्वत्र विजयम यशः च नित्यम प्रदाय हुम फट स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्रायो महासंहार रूपायो एकादश मूर्तये उग्र तेजायो सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनम नित्यम रक्ष रक्ष मम कीर्तिम आयुः च अखंडम कुरु कुरु अभयम प्रदाय प्रदाय सर्वत्र विजयम यशः च नित्यम प्रदाय हुम फट स्वाहा। ॐ हराम ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम ह्रीं हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हरां ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हरां ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हरां ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हरां ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हरां ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हरां ह्रीं हुरुं भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणाम मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्ट कर्मं दोषं पाशं सर्वं भंजय भंजय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्न नाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। ॐ हराम हिरिम हुरुम भैरव नरसिंह वक्त्राय महासंहार रूपाय एकादश मूर्तये उग्र तेजाय सर्वशत्रूणां मूलय तत्क्षणं विलयं कुरु कुरु शत्रु अस्तित्वं शून्यं कुरु कुरु सर्वं नाशं कुरु कुरु दुष्टकर्मं दोषं पाशं सर्वं भञ्जय भञ्जय अरिपक्षस्य बलं तेजं प्रतिपलं क्षीणय क्षीणय संहारं कुरु कुरु मम रक्षणं विघ्ननाशं नित्यं कुरु कुरु मम सौख्यं वर्धय वर्धय सर्व सौभाग्य प्राप्तये मम जीवनं नित्यं रक्ष रक्ष मम कीर्तिम आयुः च अखण्डं कुरु कुरु अभयं प्रदाय प्रदाय सर्वत्र विजयं यशः च नित्यं प्रदाय हुं फट् स्वाहा। जीवन भर शत्रु बाधा से मुक्त रहने के लिए आप सही कर्म करते रहें और आज से शुरू करते हुए 108 दिन तक नित्य दिन एक बार जब भी आपको समय मिले इस मंत्र पाठ को बजाकर पूरा श्रवण करें। मंत्र को लाइक, वीडियो को शेयर करें और अगर आप नए दर्शक हैं तो चैनल को सब्सक्राइब करके दरबार की घंटी बजाना न भूलें। इन तीन देवों पर भरोसा रखें, आपका जीवन हमेशा शत्रु बाधा से मुक्त और खुशहाल रहेगा। भक्तों।